तङ्गावोदास्योश्वानो विन्देयं पुरुषाणहम् यसति प्रियदा भूत्वा जिह्यादाद्यवन्वहं क्रियः पण्डितः सञ्जासीकामश्च ततं जवेत् ॐ यातवेदसे सुनवामसोममनाति यतो निदहाति वेदः सनः पर्षदति विश्वानावे वसन्तं दुरिताग्निः तामग्निवन्दां धमसाज्वलन्तीं वैरोचनीं कर्मबलेशजुष्टाः दुर्गां देवीकं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं बालयो नव्योऽस्मान् स्वस्ति विरतितत्कानि विश्वा पुरुश्च पृथ्वी बहुला न पुर्वी पवातोकाय तनयाय संयोः विश्वाधिनो दुर्गः जातवेदः सिन्धन्ननामादुरिदादिमनिषि अग्ने प्रणमुनामृगानास्माकं वाक्यमिदा तनूनाम् कृतनादिजगं धमानमुग्रमग्निकं भवेम परमासदस्तात् सनः पर्षदति दुर्गाणि विस्ताक्षामध्येवादिर्याग्निः प्रज्योतिकमेभ्योः परेशधाश्च होतानं यत्ससस्ति स्वाध्याग्ने धनवं विप्रजस्वास्मभ्यं च सौभगमायजस्वा